Hare Krishna, Krishna Krishna,
Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama. Hare Krishna, dear devotees. I welcome all of you on behalf of ISKCON Mangalore to this Shloka recitation program. So on the auspicious day of Ekadashi, we are going to recite 700 shlokas of Bhagavad Gita. So which is very auspicious to recite on Ekadashi day with the association of devotees. I would request all the reciters to prefix their name with the chapter number so that it will be easy for me to locate you. And I request all the reciters, please stay muted and follow the reciter. At the end of each chapter, we are going to unmute everyone and you can chant Hare Krishna Mahamantra. Let us chant Hare Krishna Mahamantra 2 times and we can proceed to the next chapter. Yes, let us start with the prayer. Om Namo Bhagavati Vasudevaya. Om Namo Bhagavati Vasudevaya. Om Namo Bhagavati Vasudevaya. Om Ajnanatimirandhasya Jnananjana Shalakaya Chakshurvunmilitam Yena Tasmai Shri Gurave Namaha. Namavom Vishnupadaya Krishna Prestaya Bhutale Srimate Bhaktivedanta Swamin iti namine. Namaste Saraswate Devi Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam. Vandeham Shri Guruhu Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam
सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं श्रीकृष्ण चैतन्य देवं श्रीराधा कृष्ण पादान् सहगणा ललिता श्रीविशाखान्वितांश्च। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानं पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्त वृंदा। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। Yes. So let us start with the Gita Mahatmya. Hare Krishna, Shobha Mataji, please be ready with the chapter 1 to share the screen. Hare Krishna Mataji. I have. Yes. Yes. Yeah. अथ गीता महात्म्या गीता शास्त्रम् इदं पुण्यं यः पठेत् प्रयथा पुमान् विष्णुपदम् अवाप्नोति भयशोकादिवर्जितः। If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. गीताध्यायनशीलस्य प्राणायामा परस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit geetambhasi snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita sugita kartavya kimmani shastra vistare ya swayam padmanabhasya mukha padmadvinisrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnurvaktradvinisritam Gita gangodakam pitva punarjanmana vidyate. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself.
सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महा. This Gita Upanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow. And Lord Krishna, who is famous as a cowherd boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectarian milk of Bhagavad Gita. Ekam Shastram Devaki Putra Geetam, Eko Devo Devaki Putra Eva. Eko mantrastasya namani yani karmapyekam tasya devasya seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Yes, Shobha Mataji, you can start sharing the screen. Hare Krishna Mataji. Is it visible? Yes, Praveena. Hare Krishna, Praveena Mataji, can you please unmute? Hare Krishna, Praveena avare unmute ಮಾಡಿ, chapter 1 start ಮಾಡಿ. Amrita Mataji, can you unmute her? She is not. I'm not able to unmute. Yes. Yes, Mataji, I will unmute. Hare Krishna Mataji. Hare Krishna. Start ಮಾಡಿ. Srimad Bhagavad Gita Pratamodhyayah Arjuna Vishada Yoga Dhritarashtra Uvacha Dharma Kshetre Kurukshetre Samaveta Yuyutsava Mamaka Pandava Shaiva Kima Kurvata Sanjaya. Sanjaya Uvacha Drishtva tu Pandavanikam Vyudam Duryodhanastada Acharya Mupasangamya Raja Vachanamabravit Pashaitam Panduputranam Acharya Mahatim Chamum Vyudam Drupada Putrena Tava Shishyena Dhimata Atra Shura Maheshwasa Bhimarjuna Samayudhi Yudhano Viratascha Drupadascha Maharataha Drishtaketu Shekitana Kashi Rajascha Viryavan Purujit Kunti Bhojascha Shaibhyascha Narapungava Yudamanusha Vikranta Uttamaujaścha Viryavan Saubhadro Draupadeyascha Sarva eva Maharataha Asmakam tu Vishishtaye Tani Bodha Dvijottama Nayaka Mama Sainyasya Sanyartam Tan Bravimite Bhavan Bhishmascha Karnascha Kripascha Samitinjaya Ashvattama Vikarnascha Saumadattistataivacha Anye cha bhavah shura Madarte tyakta jivitaha Nana shastra praharana Sarva yuddha visharada Aparyaptam tadasmakam Balam Bhishma Bhirakshitam
पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयेन हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योचे शङ्खं दद्मो प्रतापवान् ततः शङ्काश्च भैर्यश्च पणवानुकगोमुखः सहसैवाभ्यहन्यन्ता सशब्दस्तु मुलोऽभवत् ततः शङ्काश्च भैर्यश्च पणवानुकगोमुख सहसैवाभ्यहन्यन्ता सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्युक्ते महती स्यन्दने स्थितौ माधवा पाण्डवाश्चैव दिव्यौ शङ्को प्रदद्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय प्रौढं दद्मौ महाशङ्कं भीमकर्मावृकोदर अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिर नकुलः सहदेवश्च सुघोषा मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वेश पृथिवीपते सौभद्रश्च महाबाहु शङ्कान् दद्मो पृथक् पृथक् सघोषोदार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा दार्ताराष्ट्रान् कपिध्वज प्रवृते शस्त्र सम्पाते धनुरुद्यम्य पाण्डवा ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयम् अच्युत यावदेशान् निरीक्षेऽहं योद्धुं कामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेऽहं य एतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षव संजय उवाच एवमुक्तो ऋषिकेशो गूढाकेशेन भारतः सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्यास्थितान् पार्थ पितृनता पितामहान् आचार्यान् तुलान् भर्तॄन् पुत्रान् पौत्रान् सखीस्तथा स्वशुरान् श्रुतश्चैव सेनयोरुभयोरपि तान् समीक्षे स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदनिदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं सृजनं कृष्ण युत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं शंसते हस्तात् त्वक्षैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि
हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवितेन वा ईर्ष्यामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणास्तक्ष्यादनानि च आचार्या पितरा पुत्रा तथैव च पितामहा मातुला श्वशुरा पौत्रौ शाला सम्बन्धिनस्तथा एतन्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते निहत्य दार्तराष्ट्रान् का प्रीति स्वजनार्दन पापमेवाशयेदस्मान् हत्वैतानाततायिना तस्मन्नारावयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् सृजनं हि कथं हत्वा सुखिनः श्याममाधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापदस्मा निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृत्स्यम् अधर्मो विभवत्युतः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रिय स्त्रीषु दृष्टा सुवाष्णेया जायते वर्णसंकरा संकरो नरका एव कुलाज्ञानं कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रिया दोषे रेते कुलाज्ञानं वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनम् उद्यता यदि मामप्रतीकारं शस्त्रं शस्त्रपाणयः दाताराशारणे हन्यो स्तन्ये क्षेमतरं भवेत् संजय उवाच एवमुक्तार्जुन संख्ये रथोपस्थौ पाविशत् विसृज्य शशरं चापं शोकसंवेग्नमानसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु श्री कृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण Hare हरे Hare Krishna, Krishna, Krishna Krishna Krishna, Krishna, Hare Hare Hare, Hare, Hare Ram, Hare Hare Ram, Rama, Ram Ram, Hare Hare. Hare Rama, Hare Hare Krishna, Rama, Krishna Krishna, Hare Hare, Hare Ram, Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Hare, Hare Krishna, Krishna Hare Krishna, Hare Rama, Hare, हरे राम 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 हरे हरे Hare Rama, राम राम Hare मंजुळा तಮ್ಮಯ್ಯ Shobha Mataji, can you please increase size? Shobha Mataji, can you please increase the size? Screen size ಸ್ವಲ್ಪ increase ಮಾಡ್ತೀರಾ ಇನ್ನೊಂದು ಸ್ವಲ್ಪ ಈ ಕಡೆ ಸಾಕ ಮಾತಾಜಿ? ಇಲ್ಲ ಈಗ ಚಿಕ್ಕದಾಯ್ತು, ನೀವು ಅದು ಝೂಮ್ ಮಾಡಬೇಕು ಇನ್ನೊಂದು ಸ್ವಲ್ಪ, ಬಟ್ ನೀವು ಸೆಂಟ್ರಲ್ಲಿ ಮಾಡಬೇಕು. ಅದನ್ನ ಸೆಂಟರಿಗೆ ಮಾಡಬೇಕು. ಓಕೆ, ಅದೇ ಮಾಡಿದೆ, ಮ್ಯಾಕ್ಸಿಮಮ್ ಆಯ್ತಿದ್ದು. ಇನ್ ಮಾಡಿದ್ರೆ ಸೈಡಿಗೆ ಹೋಗುತ್ತೆ. ಫುಲ್ ಸ್ಕ್ರೀನ್ ಅಂತ ಮಾಡಿ. ಫುಲ್ ಸ್ಕ್ರೀನ್ ಆಪ್ಷನ್ ಇಲ್ವಾ ಅಲ್ಲಿ?
ಫುಲ್ ಸ್ಕ್ರೀನ್ ಇಲ್ಲ, ಸೆಂಟ್ರಿಂಗ್ ಇದೆ, ಸೆಂಟ್ರಿಂಗ್ ಮಾಡಿದೆ. ಎಸ್ ಮಂಜುಳಾ ತಮ್ಮಯ್ಯ ಪ್ಲೀಸ್ ನಿಮ್ದು ತುಂಬಾ ಚಿಕ್ಕದು ಬರ್ತಾ ಇದೆ ಸ್ಕ್ರೀನು, ಅದಕ್ಕೆ. ಈಗ ಚಿಕ್ಕದೇ ಇದೆ, ಇನ್ನೊಂದು ಸ್ವಲ್ಪ ಝೂಮ್ ಮಾಡಿ, ಇದು ಮಾಡಿ, ಇನ್ನೊಂದು ಸ್ವಲ್ಪ ಮಾಡಿ. ಎಸ್ ಮಂಜುಳಾ ತಮ್ಮಯ್ಯ ಅವರೇ, ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ, ಸ್ಟಾರ್ಟ್ ಮಾಡಿ. ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತಾ ಅಥ ದ್ವಿತೀಯೋಧ್ಯಾಯಃ ಸಾಂಖ್ಯಯೋಗಃ ಗೀತಾಸಾರ ಸಂಗ್ರಹ. ಸಂಜಯ ಉವಾಚ ತಂ ತಥಾ ಕೃಪಯಾವಿಷ್ಟಂ ಅಶ್ರುಪೂರ್ಣಾಕುಲೇಕ್ಷಣಂ ವಿಷೀದಂತಮಿದಂ ವಾಕ್ಯಂ ಉವಾಚ ಮಧುಸೂದನಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಕುಲಸ್ತ್ವಾ ಕಲ್ಮಷಮಿದಂ ವಿಷಮೇ ಸಮುಪಸ್ಥಿತಂ ಅನಾರ್ಯಜುಷ್ಟಂ ಸ್ವರ್ಗಮ್ಯಂ ಕೀರ್ತಿಕರಮರ್ಜುನಂ ಕ್ಲೈಬ್ಯಂ ಆಸ್ಮಗಮಃ ಪಾರ್ಥ ನೈತತ್ವಯ್ಯುಪಪದ್ಯತೆ ಕ್ಷುದ್ರಂ ಹೃದಯ ದೌರ್ಬಲ್ಯಂ ತ್ಯಕ್ತೋತ್ವಿಷ್ಟಾ ಪರಂತಪ. ಅರ್ಜುನ ಉವಾಚ ಕಥಂ ಭೀಷ್ಮಾಮಹಂ ಸಂಖ್ಯೆ ದ್ರೋಣಂ ಚ ಮಧುಸೂದನ ಇಷುಭಿಃ ಪ್ರತಿಯೋತ್ಸಾಮಿ ಪೂಜಾರ್ಹ ವರಿಸೂದನ. ಗುರೂನ್ ಹತ್ವಾ ಹಿ ಮಹಾನುಭಾವಾನ್ ಶ್ರೇಯೋ ಭೋಕ್ತುಂ ಭೈಕ್ಷಮಪಿ ಹಲೋಕೆ ಹತ್ವಾರ್ಥಕಾಮಾಂಸ್ತು ಗುರೂನಿಹೈವ ಭುಂಜೀಯ ಭೋಗಾನ್ ರುಧಿರ ಪ್ರದಿಗ್ಧಾನ್. ನ ಚೈಯದ್ವಿದ್ಮಃ ಕತರನ್ನ ಗರೀಯೋ ಯದ್ವಾ ಜಯೇಮ ಯದಿ ವಾ ನು ಜಯೇಯುಃ ಯಾನೇವ ಹತ್ವಾ ನ ಜಿಜೀವಿಷಾಮವ್ಯವಸ್ಥಿತಾಃ ಪ್ರಮುಖೇ ಧಾರ್ತರಾಷ್ಟ್ರಾಃ. ಕಾರ್ಪಣ್ಯದೋಷೋಪಹತ ಸ್ವಭಾವಃ ಪೃಚ್ಛಾಮಿ ತ್ವಾ ಧರ್ಮ ಸಮ್ಮೂಢಚೇತಾಃ. ಯಚ್ಛ್ರೇಯಃ ಸ್ಯಾನ್ನಿಶ್ಚಿತಂ ಬ್ರೂಹಿ ತನ್ಮೇ ಶಿಷ್ಟಸ್ತೆಹಂ ಶಾಧಿ ಮಾಂ ತ್ವಾಂ ಪ್ರಪನ್ನಂ. ನಹಿ ಪ್ರಪಶ್ಯಾಮಿ ಮಮಾಪನುದ್ಯಾತ್ ಯಚ್ಛೋಕಮುಚ್ಛೋಷಣಮಿಂದ್ರಿಯಾಣಾಂ ಅವಾಪ್ಯ ಭೂಮಾವಸಪತ್ನಂ ವೃದ್ಧಂ ರಾಜ್ಯಂ ಸುರಾಣಾಮಪಿ ಚಾಧಿಪತ್ಯಂ. ಸಂಜಯ ಉವಾಚ ಏವಮುಕ್ತ್ವಾ ಹೃಷೀಕೇಶಂ ಗುಡಾಕೇಶಂ ಪರಂತಪಃ ನಾಯೋತ್ಸ್ನ್ಯ ಇತಿ ಗೋವಿಂದ ಮುಕ್ತ್ವಾ ತೂಷ್ಣೀಂ ಬಭೂವಃ. ತಮುವಾಚ ಹೃಷೀಕೇಶಃ ಪ್ರಸಹನ್ನಿವ ಭಾರತ ಸೇನಯೋರುಭಯೋರ್मध्ये ವಿಷೀದಂತಮಿದಂ ವಚಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಅಶೋಚ್ಯಾನನ್ವಶೋಸಸ್ತ್ವಂ ಪ್ರಜ್ಞಾವಾದಾಂಶ್ಚ ಭಾಷಸೆ ಗತಾಸೂತ ಗತಾಸುಂ ಚ ನಾನುಶೋಚಂತಿ ಪಂಡಿತಾಃ. ನ ತ್ವೇವಾಹಂ ಜಾತು ನಾಸಂ ನ ತ್ವಂ ನೇಮೇ ಜನಾಧಿಪಾಃ ನ ಚೈವ ನ ಭವಿಷ್ಯಾಮಃ ಸರ್ವೇ ವಯಾಮತಃ ಪರಂ. ದೇಹಿನೋಸ್ಮಿನ್ ಯಥಾ ದೇಹೇ ಕೌಮಾರಂ ಯೌವನಂ ಜರಾ ತಥಾ ದೇಹಾಂತರ ಪ್ರಾಪ್ತಿ ಧೀರಸ್ತತ್ರ ನ ಮುಹ್ಯತಿ. ಮಾತ್ರ ಸ್ಪರ್ಶಾಸ್ತು ಕೌಂತೇಯ ಶೀತೋಷ್ಣ ಸುಖ ದುಃಖದಾಃ ಆಗಮಾಪಾಯಿನೋ ನಿತ್ಯಾ ಸ್ತಾಂತಿ ತಿಕ್ಷಸ್ತ್ವ ಭಾರತ. ಯಂ ಹಿ ನ ವ್ಯಥಯಂತೆ ತೇ ಪುರುಷಂ ಪುರುಷರ್ಷಭ ಸಮಾ ಸುಖ ದುಃಖಂ ಧೀರಂ ಸೋಮೃತತ್ವಾಯ ಕಲ್ಪತೆ. ನಾಸತೆ ವಿದ್ಯತೆ ಭಾವೋ ನಾಭಾವೋ ವಿದ್ಯತೆ ಸತಃ ಉಭಯೋರಪಿ ದೃಷ್ಟೋಂತಸ್ತ್ವಾ ನಯೋಸ್ತತ್ವದರ್ಶಿಭಿಃ. ಅವಿನಾಶೋ ತು ತದ್ವಿದ್ಧಿ ಯೇನ ಸರ್ವಮಿದಂ ತತಂ ವಿನಾಶಮವ್ಯಯಸ್ಯೇನ ಕಶ್ಚಿತ್ ಕರ್ತೃಮರ್ಹತಿ. ಅಂತವಂತ ಇಮೇ ದೇಹ ನಿತ್ಯಸ್ತೋಕ್ತಾಃ ಶರೀರಿಣಃ ಅನಾಶಿನೋ ಪ್ರಮೇಯಸ್ಯ ತಸ್ಮಾದ್ ಯುಧ್ಯಸ್ವ ಭಾರತ.
या येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदविनाशिनं नित्यं यायेनामजमव्ययं कथं सा पुरुषः पार्थ कं घातायति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं चन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमाद्याह्यो यमक्लेदो सोष्णुषो एव च नित्यसर्वागतः स्थाणु रचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयं मा विकार्यो यमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथा चैनं नित्यजातो नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्मामृतस्य च तस्मादपरिहारेऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यम् आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवोद्धेयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मामपि चावेक्ष न विकम्पितुमर्हसि धर्म्याद्य युद्धात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारामपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथा चेत्त्वं धर्म्यमिमं संग्रामं न करिष्यसि तत्स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां संभावितस्य च कीर्तिं मरणादतिरिच्यते भयाद्रणादुपरतं मंसन्ते त्वां महारथाः येषं च त्वं बहुमतो भूत्वा यास्यसि लाघवन् अव्याच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखातरं नु किम् Yes, Netra Mohan. Please unmute. Hare Krishna, Netra Mohan. Unmute. माताजी Ah, अतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीन् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वं लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते भीता साख्या बुद्धिर्योगा त्रिमा शृणु बुद्धयुक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्
व्यवसायात्मिका बुद्धि रेकेय कुरु नन्दन बहुशाखाहनन्तश्च बुद्धयो व्यवसायिनां यामिमं पुष्टितं वाचं प्रवद्यन्त विपश्चितः वेदवादरता पार्थ न्यन्यदा स्थितिवादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदं क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया प्रवृत चेतसां व्यवसायात्मिका बुद्धि समाध्वो न विधीयते त्रैगुण्य विषया वेद निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्य संतस्तो निर्योगक्षेम आत्मवान् यावानर्थ उदापाने सर्वत्व संप्लतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलार्हेतुर्मा ते संगोऽस्त कर्मणि योगस्थ कुरु कर्माणि संगं त्यक्ता धनञ्जय सिद्धा सिद्ध्यो समभूत्वं समत्वा योगयुज्यते दूरेणाय वरं कर्म बुद्धियोग धनञ्जय बुद्धो शरणमन्निच्छ कृपाणां फलहेतव बुद्धियुक्तो जहातिह उभे सुकृत दृष्टते तस्माद् योगय युज्यस्व योगा कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्ता मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त नामयां यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोत्रव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदास्तास्यानि निश्चला समाधावाचला बुद्धि तदा योगामप्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितादिं किं प्रभाषेष किमासीत व्रजेत किं श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनैवात्मना तुष्टा स्थिता प्रज्ञस्तदुच्यते दुष्टे दुःखेष्टानो दिग्ददमन् सुखेषु विगता स्पृहा वीतरागा भया क्रोधः स्मितादिमुनिरुच्यते यः सर्वत्राणाभिस्नेहा तत्रात्रप्याशुभाशुभं नम्बिनन्दन्ति न दृष्टे तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोगानीव सर्वशः इन्द्रियाणीन्द्रियायार्थे व्यत्यस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनां रसावर्जं रसोऽप्यस्य परं दृष्टा निवर्तते यततो यापि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यानतो विषयन् पुंसा संगस्तेषुपजायते संगस्तसंजायते कामा कामात् क्रोधाभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् श्रुतिविभ्रमः श्रुतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषावियत्रेस्तु विषयानेन्द्रियश्चरान् आत्मवर्षे विधेतात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो याशो बुद्धिर्पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावायुतं शान्ति प्रशान्तस्य कुतः सुखम्
इन्द्रियाणाम् ईचरतं यन्मनोनं विधायते तदस्य हरति प्रज्ञं वायुर्नो वा विभंससि तस्मादस्य महाबाहो निर्गुहितानि सर्वशः इन्द्रियाणीन्द्रियार्थभ्य तस्य प्रज्ञा प्रतिष्ठिता यानीशा सर्वभूतानां तस्य जागृति संयमी यस्यं जागृति भूतानि सा निशा पश्यतो मुनिः आपूर्णमायामचलं प्रतिष्ठं समुद्रमापं प्रविशन्ति यद्वत् तद्वत् कामं य प्रविशन्ति सर्वे स शान्तिनाप्नोति न कामकामी विहाय कामन्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थां नैनं प्राप्य विमुह्यति स्थित्वा स्यमतकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण हरे कृष्ण हरे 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 राम हरे राम हरे हरे कृष्ण हरे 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 राम हरे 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 राम हरे राम कृष्ण राम हरे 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 राम हरे राम हरे राम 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 हरे राम हरे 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 कृष्ण राम हरे कृष्ण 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 हरे राम राम हरे हरे राम हरे राम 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 हरे राम कृष्ण देविका माताजी ಚಾಪ್ಟರ್ 5 ಅಲ್ವಾ ನೀವು ಚಾಪ್ಟರ್ 3 ಅಲ್ವಾ ನೀವು 5 ಅಂತ ಹಾಕಿದ್ರಿ ಅದಕ್ಕೆ ಓಕೆ ನಿಮ್ಮ ರೀನೇಮ್ ಮಾಡುವಾಗ ಚೇಂಜ್ ಆಗಿದೆ ಓಕೆ ಮಾತಾಜಿ ಓಕೆ ಓಕೆ ಸಾರಿ ನೋ ಪ್ರಾಬ್ಲಮ್ ಇಟ್ಸ್ ಓಕೆ अथ तृतीयोऽध्यायः अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव वाम्ये श्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहम् आप्नुयम्। श्री भगवान् उवाच लोकेऽस्मिन्द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्माणम् अनारम्भ्य नैष्कर्ष्यं पुरुषोष्णते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणम् अपि जातु तिष्ठत्य कर्मकृत कार्यते ह्यवश्य कर्म सर्वप्रकृते जैर्गुणैः कर्मानिन्द्रियाणि संयम्य या अस्ते मनसा स्मरन् इन्द्रियार्थान्निर्मूढात्मा मिथ्याचारः उच्यते यस्विन्द्रियाणि मनसा नियम्यारम्भतेऽर्जुन कर्मेन्द्रिये कर्मयोगम् आसक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरायात्रापि चाते न प्रसिद्धेद् कर्मणः यज्ञार्थकर्मणोऽन्यत्र लोकयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर सह यज्ञप्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्वम् एष वो स्विष्टकामद
देवान् भावयातानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयापरम् अवप्सता इष्टोन् भोगानि वो देव दास्यन्ते यज्ञभावितः तैर्दत्तान् अप्रदायोभ्यः यो भुक्तेस्तेन एव सः यज्ञशिष्टाशिनात् सन्तः मुच्यन्ते सर्वकल्बिषैः भुजन्ते ते त्वगं पापः ये पचन्तात्मकारणात् अन्नद्भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञद्भवति पर्जन्यः यज्ञकर्मा समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तेयति हयः अघोरिन्द्रियारामः मोघं पार्थ स जीवति यस्मात् आत्मरितेरेव रेवस्य आध्यात्मतृप्तश्च मानवः आत्मेनेव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्या कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः तस्मादस्तक सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परम् आप्नोति पूरुषः कर्मणैव हि संसिद्धिम् अस्तित्ता जनकादयः लोकसङ्गहमेवापि समास्पर्शन् कर्तुं हर्हसि यद्याद् आचरति श्रेष्ठः तद्देवेतरुजनः स यात्परणं कुरोते लोकस्तद् अनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोलेषु किंचन नानावक्तम् अवक्तव्यं वर्त एव च कर्मणि यदि यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सेदियुरो मे लोका न कुर्यं कर्म चेदहम् संकरस्य च कर्तस्य उपाहन्यम् इमं प्रजा सक्तकर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा आसक्त चीकेषु लोकसङ्गहम् न बुद्धिभेदं जनायेद अज्ञानं कर्म संगिनां जोषयेत सर्वकर्माणि विद्वान् युक्त समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववितु महाबाहो गुणकर्म विभागयोः
गुणगुणेषु वर्तन्ते इति मत्सा न सज्जते प्रकृतेर्गुणसम्मूढः सज्जन्ते गुणकर्मसु तान कृत्स्नविदो मंधान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यादात्मचेतसा निरशीर्निर्माम भूत्वा युद्धस्व विगतजरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूर्यन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदा अभ्यसूर्यन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढस्तान् विद्धेनष्टन अचेतसः सदृशं चेष्टेति स्वास्यः प्रकृतेर्ज्ञान आवनपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियासार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशम् आगच्छे तौ यस्यौ परिपन्तिनौ श्रेयान् स्वधर्म विगुणः परधर्मार्थ स्वनिष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावः अर्जुन उवाच अत केन प्रयुक्तयं पापं चरति पूरुषः अन्निश्चन्नपि वाष्णेय बलदिवा नियोजितः श्रीभगवान् उवाच काम एष क्रोध एषः रजगुणः समुद्भवः महाशनो महापाप्मा विद्येनम् इहं वैरिणम् धूमेनाव्रियते वह्निर्यथादर्शो मलेन च यतोल्बेनावृतो गर्भः तथा तेनेदम् आवृतं ज्ञानमेतेन ज्ञानेन्यो नित्यवैरिणा कामरूपेण कौन्तेय दुष्परेणेन च इन्द्रियाणि मनोबुद्धि आस्यदिष्टानुमुच्यते एतैर्विमोहयेतेष ज्ञानम् आवृत्य देहिनम् तस्मात् त्वम् इन्द्रियाण्यद्धौ नियम्य भरतऋषभा पाप्मानं प्रजहिहेन्यं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तो परा बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थाप्यात्मानम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः।
Hare Krishna, Hare Krishna, Krishna Krishna Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare Hare. Rama, Hare Rama, Rama Rama Rama, Rama, Hare Hare Hare. Hare. Hare Rama, Hare Krishna, Rama, Hare Krishna Krishna, Krishna Hare Hare Hare, Hare. Hare Rama, Hare Hare Rama, Hare Rama. Hare, Hare Rama, Hare Rama, Rama Rama, Hare Rama Hare. Rama Hare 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 Krishna, Krishna Krishna Hare Hare Hare, Krishna Hare Krishna Hare Hare Rama, Hare Hare. Hare Krishna, Krishna Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. Chapter 4, Supriya. Did I say Supriya? Hare Krishna, Supriya. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. Hare Krishna. ಆರಂಭ ಮಾಡಬಹುದಾ ಮಾತಾಜಿ? ಹಾ ಹಾ ಓಕೆ. ಆಕ್ಚುಲಿ ನಾನು ನಿಮ್ಗೆ ಹೇಳಿರ್ಲಿಲ್ಲ ಅಲ್ವಾ ಚಾಪ್ಟರ್ 4 ಅಂತ ಹೇಳಿದ್ನ ಮುಂಚೆ? ಇಲ್ಲ ಇಲ್ಲ ಹೇಳಿಲ್ಲ. ನೀವು ನಿಮ್ಗೆ ಕಾನ್ಫಿಡೆನ್ಸ್ ಇದೆಯಾ ಓದೋದಕ್ಕೆ? ಓದ್ತೀನಿ. ಎಸ್ ಓದಿ. ಓದ್ಬೋದಾ? ತುಂಬಾ ನಾಯ್ಸ್ ಇದೆ ಬ್ಯಾಕ್ ಗ್ರೌಂಡ್ ನಾಯ್ಸ್. ಟೇಕ್ ಕೇರ್ ಆಫ್ ಯುವರ್ ಬ್ಯಾಕ್ ಗ್ರೌಂಡ್ ನಾಯ್ಸ್. ಓಕೆ. ಇಲ್ಲ ಇಲ್ಲ ಬ್ಯಾಕ್ ಗ್ರೌಂಡ್ ಏನು ನಾಯ್ಸ್ ಇಲ್ಲ. ಓಕೆ ಸ್ಟಾರ್ಟ್ ಮಾಡಿ. ಶ್ರೀಮದ್ಭಗವದ್ಗೀತಾ ಚತುರ್ಥೋಧ್ಯಾಯಃ ಜ್ಞಾನ ಕರ್ಮ ಸನ್ಯಾಸ ಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಇಮಂ ವಿವಸ್ವತೆ ಯೋಗಂ ಪ್ರೋಕ್ತವಾನಾಹಮವ್ಯಯಂ ವಿವಸ್ವಾನ್ಮನವೇ ಪ್ರಾಹ ಮನುರಿಕ್ಷ್ವಾ ಕವೇ ಬ್ರವೀತ್. ಏವಂ ಪರಂಪರಾ ಪ್ರಾಪ್ತಾಂ ಮಿಮಂ ರಾಜರ್ಷಯೋ ವಿದುಃ ಸಕಾಲೇ ನೇಹ ಮಹತಾ ಯೋಗೋ ನಷ್ಟಂ ಪರಂತಪ. ಸಾ ಏವಂ ಮಯಾ ತೇಭ್ಯಾಂ ಯೋಗ ಪ್ರೋಕ್ತಾ ಪುರಾತನಃ ಭಕ್ತೋಸಿ ಮೇ ಸಖಾ ಚೇತಿ ರಹಸ್ಯಂ ಹೇತದುತ್ತಮಂ. ಅರ್ಜುನ ಉವಾಚ ಅಪರಂ ಭವತೋ ಜನ್ಮ ಪರಂಜನ್ಮ ವಿವಸ್ವತಃ ಕಥಂ ಮೇ ದ್ವಿಜಾನೀಯಾನ್ ತ್ವಾಮಾಧೌ ಪ್ರೋಕ್ತವಾನಿತಿ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಬಹೂನಿ ಮೇ ವ್ಯತೀತಾನಿ ಜನ್ಮಾನಿ ತವ ಚಾರ್ಜುನ ತಾನ್ಯಹಂ ವೇದ ಸರ್ವಾಣಿ ನ ತ್ವಂ ವೇದ್ಧ ಪರಂತಪ. ಅಜೋಪಿ ಸನ್ನವಯಾತ್ಮ ಭೂತಾನ್ಯಮೀಶ್ವರೋಪಿ ಸನ್ ಪ್ರಕೃತಿಂ ಸ್ವಾಮಧಿಷ್ಠಾಯ ಸಂಭವಾನ್ಯಾತ್ಮ ಮಾಯೆಯಾ. ಯದಾ ಯದಾ ಹಿ ಧರ್ಮಸ್ಯ ಗ್ಲಾನಿರ್ಭವತಿ ಭಾರತ ಅಭ್ಯುತ್ಥಾನಮಧರ್ಮಸ್ಯ ತದಾತ್ಮಾನಂ ಸೃಜಾಮ್ಯಹಂ. ಪರಿತ್ರಾಣಾಯ ಸಾಧೂನಾಂ ವಿನಾಶಾಯ ಚ ದುಷ್ಕೃತಾಂ ಧರ್ಮ ಸಂಸ್ಥಾಪನಾರ್ಥಾಯ ಸಂಭವಾಮಿ ಯುಗೆ ಯುಗೆ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಜನ್ಮ ಕರ್ಮ ಚ ಮೇ ದಿವ್ಯಾಂ ಮೇವಂ ಯೋ ವೇತ್ತಿ ತತ್ವತಃ ತ್ಯಕ್ತ್ವಾ ದೇಹಂ ಪುನರ್ಜನ್ಮ ನೈತಿ ಮಾಮೇತಿ ಸೋರ್ಜುನ. ವೀತರಾಗಾ ಭಯಕ್ರೋಧ ಮನ್ಮಯ ಮಾಮುಪಾಶ್ರಿತಾಃ ಬಹವೋ ಜ್ಞಾನ ತಪಸಾ ಪೂತಾ ಮದ್ಭವ ಮಾಗತಾಃ. ಯೇ ಯಥಾ ಮನ್ ಪ್ರಪದಂತ್ಯೇ ತಾಂಸ್ತಥೈವ ಭಜಾಮ್ಯಹಂ. ಮಮ ವರ್ತ್ಮಾನುವರ್ತಂತೆ ಮನುಷ್ಯಾ ಪಾರ್ಥ ಸರ್ವಶಃ. ಕಾಂಕ್ಷಂತ ಕರ್ಮಾಣಂ ಸಿದ್ಧಿಂ ಯಜಂತ ಇಹ ದೇವತಾಃ. ಕ್ಷಿಪ್ರಂ ಹಿ ಮಾನುಷೇ ಲೋಕೆ ಸಿದ್ಧಿರ್ಭವತಿ ಕರ್ಮಜಾ. ಚಾತುರ್ವಣ್ಯಂ ಮಯಾ ಸೃಷ್ಟಂ ಗುಣಕರ್ಮ ವಿಭಾಗಶಃ. ತಸ್ಯ ಕರ್ತಾರಮಪಿ ಮಾನ್ ವಿದ್ಯಾ ಕರ್ತಾರಮವ್ಯಯಂ. ನಾಮಾನ್ ಕರ್ಮಾಣಿ ಲಿಪ್ಪಂತೆ ನ ಮೇ ಕರ್ಮ ಫಲೇ ಸ್ಪೃಹಾ.
इति मान् योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं। किं कर्म किमर्थेति किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञत्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं च विकर्मणः। अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म ह्यः पश्येद कर्मणि च कर्म यः। स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्मकृत्। यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्या तृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चिन्तात्मा त्यक्त सर्वपरिग्रहः। शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः। समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः। यज्ञाय चरता कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्म अविर्ब्रह्मग्नो ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्मज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनीन्द्रियाण्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्याम् इन्द्रियाग्निषु जुह्वति। सर्वाइन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञस्तपोयज्ञा योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च यत्ते संशितव्रताः। श्रीभगवानुवाच अपने जुह्वति प्राणं प्राणेपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपरे नियताहारं प्राणन् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। यज्ञशिष्टामृता भुजो यान्ति ब्रह्म सनातनम्। नायं लोकोऽस्त्य यज्ञश्च कुतोऽन्यः कुरु सत्तमा। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे। कर्मजान् विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्ष्यसे। श्रेयन् द्रव्यमयद्यज्ञा ज्ञानयज्ञ परन्तपं सर्वं कर्मखिलं पार्थ ज्ञाने परिसमप्यते।
श्रीभगवानुवाच तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञत्वा न पुनर्मोहा मेवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यास्यात्मन् यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिग्नोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धा कालेनात्मनि विन्दति श्रीभगवानुवाच श्रद्धावान् लभते ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति अग्नश्च श्रद्धदानश्च सम्यात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संचयात्मनः श्रीभगवानुवाच योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं रुस्थं ज्ञानासिनात्मनः चित्वैत्नं संशयं योगां मातिष्ठोतिष्ठ भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे हरे। Yes, Harini, chapter 5. Please unmute, Harini. Yes. अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत् सांख्ये प्राप्यते स्थानं तत् योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन्
अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् ग्रहणन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्र विमावसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशे नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्त्वं तन कर्माणि लोकस्य सृजति प्रभुः न कर्मफलं फलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुम् अज्ञेनानावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितम् आत्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रह्यशेत् प्रियं प्राप्य नोद्विज्येत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेषु असक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोग युक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव य सोढुं प्राक्शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः ततान्त ज्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधा यतात्मानः सर्वभूतिहिते रतः कामक्रोध वियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्ष च एव अन्तरे भ्रुवो प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रिया मनोबुद्धिः मुनिर्मोक्षपरायणः विगत इच्छा भयक्रोधः या सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं रक्षति ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरे कृष्णा कृष्णा हरे राम हरे राम हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण हरे कृष्ण। Yes, Hetal, chapter 6, Hetal. हरे कृष्ण माता जी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्याय ध्यानयोगः। श्रीभगवानुवाच अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः
योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हि निन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानं वसादयेत् आत्मेव ह्यात्मनोर्बन्धु आत्मेव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मेवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मेव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्तात्मा कुटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सूर्यमित्रनुदासीन मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगीं युञ्जितः सततम् आत्मनं रहसि स्थितः एकांकी यत चित्तात्मा निराशीरपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युचित्तं नातिनीचं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगम् आत्मविशुद्धये समं क्राय विरोक्षिरो ग्रीवं धारायन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रसन्नात्मा विगतर्भि ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जनेवं सदात्मानं योगी नियतमानस शान्तिं निर्वाण परमा मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनाश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्तहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनेवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा तथा दीपो निवतस्थो नेङ्गते सापमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्तात्मनि तुष्यते सुखम् आत्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियः वेत्ति यत् न चैवायं स्थिरश्चलति तत्त्वतः यं लब्धा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निर्वण्यचेतसा संकल्प प्रभवान् कामा त्यक्त्वा सर्वान् शेषतः मनसेवेन्द्रियग्रामं विनियम्यं समन्ततः शनैः शनैरुपरमेद बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियत्मेतत् आत्मन्येव वशं नयेत्
प्रशान्तमनसं येन योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मष सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखं स्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्व च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोऽप्यमेन सर्वत्र समं पश्यति योऽर्जुनः सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतहास्यं न पश्यामि चञ्चलत्वात् स्थिते स्थिरम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवन् दृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप्य इति मे मतिः वश्यात्मना तु यतता शक्यो व्याप्नु उपायतः अर्जुन उवाच अयतिः श्रद्धयोपेतो योगाञ्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिनो भयविभ्रष्ट छिन्नाभ्रमिव नश्यति अप्रतिष्ठितो महाबाहो विमूढो ब्रह्मणा पथि एतत् मे संशयं कृष्ण छेतुमर्हस्य शेषतः त्वदन्यः संशयस्वास्य चेतान्यह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनास्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोका नुषित्वा श्वासतिः समा शुचीनां श्रीमतां गेहे योगभ्रष्टविजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्वि दुर्लभतरं लोके जन्म यदि दृश्यम् तत्रं तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव हीयते हव्यशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्मा संसिद्धं ततो याति परागतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्यो मतोऽधिकः कर्मिभ्यः स्वाधिको योगी तस्माद् योगी भवार्जुनः योगिनामपि सर्वेषां मद्गतेनान्तरात्मनः श्रद्धावान् भजते यो मां समे युक्ततमो मतः ओम तत्सदिति श्रीमद्भागवतगीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ध्यान योग नाम षष्ठोऽध्यायः हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे राम हरे हरे राम हरे राम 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 हरे हरे कृष्ण हरे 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 कृष्ण हरे हरे राम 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 हरे हरे राम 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 हरे हरे दीपल हरे कृष्णा प्लीज अनम्यूट
Deepal. हरे कृष्ण माताजी। Hare Krishna. ओम नमो भगवते वासुदेवाय इति सप्तमो अध्यायः ज्ञान विज्ञान योगः। श्री भगवान उवाच मय्यासक्त मना पार्थ योगं युञ्जन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तृच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषत यज्ञात्वनेह भूयो न ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्वि मे परां जीवभूता महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं न्यायं किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽम्यप्सु कौन्तेय प्रभास्मि शशिसूर्ययो। प्रणव सर्ववेदेषु शब्दः खे पुरुषं दृश। पुण्यगन्ध पृथिव्यां च तेजश्चामि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्वि पार्थ सनातनं। बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवता चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्वि न त्वहं तेषु ते मयि। त्रिभिः गुणमये भावे एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। देवी एषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां निरन्तति। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा। मययाप्यहत ज्ञाना आसुरं भावमाश्रिता। चतुर्विद्या भजन्ते मां जना सुकृतिनोऽर्जुन। आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्ति विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रिय। उदारा सर्व एवेते ज्ञानी त्वात्मेव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्म जन्मान्ते ज्ञानवान् मां प्रपद्यते। वासुदेव सर्वमिति स महात्मा सुदुर्लभ। कामेस्ते हितज्ञाना प्रपद्यन्ते न्यदेवता। तं नियममास्थाय प्रकृत्या नियता स्वया। यो यां तनुभक्त
श्रद्धयार्चितुमिच्छति तस्य तस्याचला श्रद्धा तामेव विदधाम्यहम् स तया श्रद्धया युक्त तस्याराधनमीहते लभते च तत कामान् मयैव विहितान् हितान् अन्तवतु फलं तेषां तद्भवत्सल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृत मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य तरन्ति ये ते ब्रह्म तद्विदु कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतानि देवं मां साधियज्ञं च ये विदु प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः श्री हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे राम हरे राम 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 हरे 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 राम हरे राम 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 हरे हरे Yes, Hare Krishna. Yes, Shobha Mataji. हरे कृष्ण Hare Krishna. अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः अर्जुन उवाच किं तत् ब्रह्मा किमाध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञं कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म सञ्जितः अधिभूतं क्षरो भावः पुरुषाश्च अधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहाभृताम्बर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरत्युद्य च मय्यार्पिता मनो बुद्धिर्मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अणोरणीयं
स्मरनुत्स्मरेद्यः सर्वस्य दातारम् अचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भुवो मध्ये प्राणाम् अवेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेद विदो वदन्ति विशन्ति यद्यतयो वितारकाः यदिच्छिन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्यन्दा आत्मना प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्यायुक्तस्य योगिनः मामुपेत्या पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मा भुवनालोकः पुनरावर्तिनोऽर्जुन मामुपेत्या तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं तेहोरात्राविदो जनाः अव्यक्ताद्व्यक्तया सर्वः प्रभावन्त्याहरागमे रात्र्यागमे प्रलीयन्ते तत्रैव अव्यक्तसञ्जिके भूतग्रामास एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभावत्याहरागमे तस्मात् परस्तस्मात् भावोऽन्यो अव्यक्तो व्यक्तसनातनः यः सा सर्वेषु भूतेषु नश्युनत् स न विनश्यति अव्यक्तोऽक्षर इत्युक्ता समाहु परमां गतिं यः प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परं पार्थ भक्त्या लभ्यस्तनन्यया यस्यन्तास्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिर्यः शुक्लः षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्मा ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णा षण्मासा दक्षिणायनं तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गते हेत्ये जगतः शाश्वते मते एकया यात्मना वृत्तिम् अन्याया आवृत्तते पुनः नैते स्मृतिपाता जनान् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपश्चु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्यैति तत्सर्वैदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नामया अष्टमोऽध्यायः
Hare Krishna, Hare Hare Krishna, Krishna, Hare Krishna Krishna, Krishna, Hare Hare Krishna, Hare, Hare Hare Hare, Rama, Hare Hare Rama, Rama, Rama Rama, Hare Hare Hare, Krishna Hare Krishna, Rama, Hare Hare Hare, Rama, Hare Rama, Hare Rama, Hare. Rama Rama, Rama, Hare Hare Hare, Rama, Rama, Hare Krishna. Requesting all the reciters, please raise your hand. Deepti. Deepti, yes. Adhyay. Okay, yes, Deepti, you can start. जय श्री कृष्ण माता जी। ओम श्री परमात्मने नमः। Some background noise is there, please take care. श्रीमद् भगवत गीता अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे सुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमनं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धानः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमाननिवर्तन्ते मृत्यु संसारवर्त्मनि। मया ततमिदं सर्वं जगद् व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं न तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। न च मान्तानि कर्माणि निबद्धन्ते धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनां श्रितः। महात्मनस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं कर्तुरहं यज्ञस् स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम्। पीताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार रुक्षामरजुयेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयः स्थानं निदानं बीजमव्ययम्। तपाम्यहं वर्षन् निगृह्णाम्योत्सृजामि च अमृतं चैव मृत्युश्च
सदसच्चाहमर्जुन त्रैविद्या मां सोमपापूतपापा यज्ञे विष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्वन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनो प्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामपि जानन्ति तत्त्वेनाश्यन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रतः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युप्रहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्यपश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजन्ते मामनन्यभाक् साधुरेव च मन्तव्यः सम्यग्व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यस्तथा शूद्रास् तेऽपि यान्ति परां गतिम् किं पुनः ब्रह्मणः पुण्या भक्तराजर्षयस्तथा अनित्यं सुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तेवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे राम हरे राम हरे राम राम हरे राम राम हरे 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 राम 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 हरे हरे राम राम हरे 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 राम Hare Krishna. 10th chapter Gayatri. I don't know which Gayatri. 3 Gayatris are here. I was asking you to raise your hand, requesting all the reciters to please raise your hand. Otherwise, how would I know which Gayatri is this? Hare Krishna. Gayatri, yes.
Hare Krishna, chapter 10, Gayatri, please raise your hand. Okay, she is not raising her hand. I don't know. Yes, who would like to chant chapter 10? If anyone is confident of chanting. Yes, Sujata B. and Mataji, Hare Krishna, unmute ಮಾಡಿ. ಹಾ ಮಾತಾಜಿ ಚಾಂಟ್ ಮಾಡ್ತೀನಿ. Chapter 10 ಓದ್ತಿರಲ್ಲ? ಹಾ ಹರೇ ಕೃಷ್ಣ. ಕಾನ್ಫಿಡೆನ್ಸ್ ಇದೆಲ್ಲ ಓದಕ್ಕೆ? ಹಾ ಓದ್ತೀನಿ ಮಾತಾಜಿ. ಶ್ರೀಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ದಶಮೋಧ್ಯಾಯಃ ವಿಭೂತಿಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ. ಕೇಳಿಸ್ತಾ ಇಲ್ವಾ ಮಾತಾಜಿ? ಮಾತಾಜಿ ಕೇಳಿಸ್ತಾ ಇಲ್ವಾ? ಒಂದ್ ನಿಮಿಷ, ಅವ್ರು ಇನ್ನೊಬ್ರು ಯಾರೋ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿದ್ದಾರೆ, ಅವ್ರನ್ನ ಅನ್ಮ್ಯೂಟ್ ಮಾಡ್ತೀನಿ. ಎಸ್ ಸುಜಾತ ಬೇನ್, ಈಗ ನೀವು ಅನ್ಮ್ಯೂಟ್ ಮಾಡ್ಕೊಳ್ಳಿ. ಓಕೆ ಮಾತಾಜಿ. ಶ್ರೀ ಬ್ರಹ್ಮಣೇ ನಮಃ. ದಶಮೋಧ್ಯಾಯಃ ವಿಭೂತಿಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ. ಭೂಯ ಏವ ಮಹಾಬಾಹೋ ಶೃಣು ಮೇ ಪರಮಂ ವಚಃ. ಯತ್ತೇಹಂ ಪ್ರಿಯಮಾಣಾಯ ವಕ್ಷ್ಯಾಮಿ ಹಿತಕಾಮ್ಯಯ. ನ ಮೇ ವಿದುಃ ಸುರಗಣಾಃ ಪ್ರಭವಂ ನ ಮಹರ್ಷಯಃ. ಅಹಂ ಆದಿರ್ಭಿಃ ದೇವಾನಾಂ ಮಹರ್ಷೀಣಾಂ ಚ ಸರ್ವಶಃ. ಯೋ ಮಾಮಜಂ ಅನಾದಿಂ ಚ ವೇತ್ತಿ ಲೋಕಮಹೇಶ್ವರಂ. ಅಸಮ್ಮೂಢಃ ಸಮರ್ಥ್ಯೇಷು ಸರ್ವಪಾಪೈಃ ಪ್ರಮುಚ್ಯತೆ. ಬುದ್ಧಿರ್ಜ್ಞಾನಂ ಅಸಮ್ಮೋಹಃ ಕ್ಷಮಾ ಸತ್ಯಂ ದಮಃ ಶಮಃ. ಸುಖಂ ದುಃಖಂ ಭವೋ ಭಾವೋ ಭಯಂ ಚ ಭಯಮೇವ ಚ. ಅಹಿಂಸಾ ಸಮತಾ ತುಷ್ಟಿಃ ತಪೋದಾನಂ ಯಶೋ ಯಶಃ. ಭವಂತಿ ಭಾವ ಭೂತಾನಾಂ ಮತ್ತ ಏವ ಪೃಥಗ್ವಿದಾಃ. ಮಹರ್ಷಯಃ ಸಪ್ತ ಪೂರ್ವೆ ಚತ್ವಾರೋ ಮನವಸ್ತತಃ. ಮದ್ಭಾವಾ ಮಾನಸಾ ಜಾತಾ ಯೇಷಾಂ ಲೋಕ ಇಮಾಃ ಪ್ರಜಾಃ. ಏತಾಂ ವಿಭೂತಿಂ ಯೋಗಂ ಸಮಮ್ಮಂ ಯೋ ವೇತ್ತಿ ತತ್ವತಃ. ಸೋ ವಿಕಲ್ಪೇನ ಯೋಗೇನ ಯುಜ್ಯತೆ ನಾತ್ರ ಸಂಶಯಃ. ಅಹಂ ಸರ್ವಸ್ಯ ಪ್ರಭವೋ ಮತ್ತಃ ಸರ್ವಂ ಪ್ರವರ್ತತೆ ಇತಿ ಮತ್ವಾ ಭಜಂತೆ ಮಾಂ ಬುಧಾ ಭಾವ ಸಮನ್ವಿತಾಃ. ಮಚ್ಚಿತ್ತಾ ಮದ್ಗತಃ ಪ್ರಾಣಾ ಬೋಧಯन्तಃ ಪರಸ್ಪರಂ. ಕಥಯन्तಶ್ಚ ಮಾಂ ನಿತ್ಯಂ ತುಷ್ಯಂತಿ ಚ ರಮಂತಿ ಚ. ತೇಷಾಂ ಸತತಯುಕ್ತಾನಾಂ ಭಜತಾಂ ಪ್ರೀತಿಪೂರ್ವಕಂ. ದದಾಮಿ ಬುದ್ಧಿಯೋಗಂ ತಂ ಯೇನ ಮಾಮುಪಯಾಂತಿ ತೇ. ತೇಷಾಂ ಏವಾನುಕಂಪಾರ್ಥಂ ಅಹಂ ಅಜ್ಞಾನಜಂ ತಮಃ. ನಾಶಯಾಮ್ಯಾತ್ಮಭಾವಸ್ಥೋ ಜ್ಞಾನದೀಪೇನ ಭಾಸ್ವತ. ಅರ್ಜುನ ಉವಾಚ. ಪರಂ ಬ್ರಹ್ಮ ಪರಂ ಧಾಮ ಪವಿತ್ರಂ ಪರಮಂ ಭವಾನ್. ಪುರುಷಂ ಶಾಶ್ವತಂ ದಿವ್ಯಂ ಆದಿದೇವಂ ಅಜಂ ವಿಭುಂ. ಅಹುಸ್ತ್ವಾಂ ಋಷಯಃ ಸರ್ವೇ ದೇವರ್ಷಿರ್ನಾರದಸ್ತತಃ. ಅಸಿತೋ ದೇವಲೋ ವ್ಯಾಸಃ ಸ್ವಯಂ ಚೈವ ಬ್ರವೀಷಿ ಮೇ. ಸರ್ವಮೇತದ್ಧೃತಂ ಮನ್ಯೇ ಯನ್ಮಾಂ ವದಸಿ ಕೇಶವ. ನ ಹಿ ತೇ ಭಗವನ್ ವ್ಯಕ್ತಿಂ ವಿದುರ್ದೇವಾನ ದಾನವಾಃ. ಸ್ವಯಂ ಏವಾತ್ಮನಾತ್ಮಾನಂ ವೇತ್ತತ್ವಂ ಪುರುಷೋತ್ತಮ. ಭೂತಭಾವನ ಭೂತೇಶ ದೇವದೇವಾ ಜಗತ್ಪತೆ. ವಕ್ತುಂ ಅರ್ಹಸ್ಯ ಶೇಷೇಣ ದಿವ್ಯಾ ಹ್ಯಾತ್ಮವಿಭೂತಯಃ. ವ್ಯಾಭಿರ್ವಿಭೂತಿಭಿರ್ಲೋಕಾನ್ ನಿಮಾಸ್ತಂ ಸ್ವಾಪ್ಯತಿಷ್ಠಸಿ. ಕಥಂ ವಿದ್ಯಾಮಹಂ ಯೋಗಿಃ ತ್ವಾಂ ಸದಾ ಪರಿಚಿಂತಯಂ. ಕೇಷು ಕೇಷು ಚ ಭಾವೇಷು ಚಿಂತ್ಯೋಸಿ ಭಗವನ್ಮಯಾ. ವಿಸ್ತರೇಣಾತ್ಮನೋ ಯೋಗಂ ವಿಭೂತಿಂ ಚ ಜನಾರ್ದನ. ಭೂಯಃ ಕಥಯ ತೃಪ್ತಿಃ ಶೃಣ್ವತೋ ನಾಸ್ತಿ ಮೇ ಮೃತುಂ. ಶ್ರೀ ಭಗವಾನುವಾಚ. ಹಂತತೆ ಕಥಯಿಷ್ಯಾಮಿ ದಿವ್ಯಾ ಹ್ಯಾತ್ಮವಿಭೂತಯಃ. ಪ್ರಾಧಾನ್ಯತಃ ಕುರು ಶ್ರೇಷ್ಠ ನ್ಯಸ್ತ್ಯಂತೋ ವಿಸ್ತರಸ್ಯ ಮೇ. ಅಹಮಾತ್ಮ ಗುಡಾಕೇಶ ಸರ್ವಭೂತಾಶಯಸ್ಥಿತಃ. ಅಹಂ ಆದಿಶ್ಚ ಮಧ್ಯಂ ಚ ಭೂತಾನಾಂ ಅಂತ ಏವ ಚ. ಆದಿತ್ಯಾನಾಮಹಂ ವಿಷ್ಣುಃ ಜ್ಯೋತಿಷಾಂ ರವಿರಂಶುಮಾನ್. ಮರೀಚಿರ್ಮರುತಾಮಸ್ಮಿ ನಕ್ಷತ್ರಾಣಾಮಹಂ ಶಶಿ.
वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनाम् अहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुर्हं गिरामस्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमन्श्वासानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां नराधिपम् आयुधानामहं वज्रं धेनूनाम् अस्मि कामधुक् प्रजन्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्ताश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं जषाणां मकरश्चास्मि स्रोतसाम् अस्मि जाह्नवी सर्गणामादिरन्तश्च मध्यं चैवाहमर्जुन आध्यात्मा विद्यानां वादः प्रवतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वः सानामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीर्वाक्च नारीणां स्मृतिर्मेधा स्मृतिक्षमाः बृहत्सामा तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वभवतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन तदस्न तदस्ति विना यस्यान् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तोक्तेशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसमुत्सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम Hare Hare. Yes, Bhushan, please unmute. हरे कृष्ण माताजी। Hare Krishna. ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया
त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरम् तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वं सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्या वा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचिद् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः
स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहूरुपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाना विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्त्रिवत्यान्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानस्तमन्तात् लोकान् समग्रान् वदनैज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णु आख्याहि मे को भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थितः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतां स्वं जहिमा व्यतिष्ठाः युध्यस्व जेतासि रणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गतं भीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दृशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते
नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् त्वनयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यव्यतिकः कृतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं न लोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमीदृन्ममेदम् व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेद न तपसा न दानेन न चेज्जया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्यः अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डवा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे राम हरे हरे राम हरे राम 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 हरे हरे राम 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 हरे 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 राम हरे राम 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 हरे हरे कृष्ण हरे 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 राम हरे Yes, Ashwini Kini, please unmute. हरे कृष्ण। Hare Krishna.
ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्री भगवान् उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः। अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छातुं धनञ्जयः। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागन् सततं कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाहि ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समः सुखशमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः मय्यार्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षां हर्षमयोद्वेगैर्मुक्तो यस्य च मे प्रियः। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसंगविवर्जितः। तुल्यनिन्दा सुतिर्मौनी संतुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 राम हरे कृष्ण हरे राम हरे हरे। श्रीधरन हरे कृष्ण प्लीज अनम्यूट। Yes. ओम असतो अज्ञानतिमिरान्धस्य No need, Prabhu. Direct you can start. Direct you can start the sloka.
13th chapter. Okay. അധ്യായം 13 പ്രകൃതി പുരുഷൻ ക്ഷേത്രജ്ഞൻ. പ്രകൃതിം പുരുഷം ചൈവ ക്ഷേത്രം ക്ഷേത്രജ്ഞമേവ ച ഏതദ്വേദിതുമിച്ഛാമി ജ്ഞാനം ജ്ഞേയം ച കേശവ. ഇദം ശരീരം കൗന്ദയ ക്ഷേത്രമിത്യഭിധീയതേ ഏതദ്യോ വേത്തി തം പ്രാഹുഃ ക്ഷേത്രജ്ഞ ഇതി തദ്യുതാ. ക്ഷേത്രജ്ഞം ചാഭിമാം വിദ്ധി സർവക്ഷേത്രേഷു ഭാരത. ക്ഷേത്രജ്ഞയോജ്ഞാനം യജ്ഞാനം മതം മമ. തക്ഷേത്രം യച്ചയാദൃച്ഛ യദ്യുഗാരി യദച്ചയത് തദയോ യത് പ്രഭാവശ്ച തത്സമാസേന മേ ശൃണു. ഋഷിഭിർബഹുധാ ഗീതം ഛന്ദോഭിർവിവിധൈഃ പൃഥഗ് ബ്രഹ്മസൂത്ര പദൈശ്ചൈവ ഹേതുമദ്ഭിർവിനിശ്ചിതൈഃ. ബ്രഹ്മവിദ്ഭിർബഹുധാ ഗീതം ഛന്ദോഭിർവിവിധൈഃ പൃഥഗ് ബ്രഹ്മസൂത്ര പദൈശ്ചൈവ ഹേതുമദ്ഭിർവിനിശ്ചിതൈഃ. മഹാഭൂതാന്യഹങ്കാരോ ബുദ്ധിരവ്യക്തമേവ ച ഇന്ദ്രിയാണി ദശൈകം ച പഞ്ചചന്ദ്രേയഗോചര. മഹാഭൂതാന്യഹങ്കാരോ ബുദ്ധിരവ്യക്തമേവ ച ഇന്ദ്രിയാണി ദശൈകം ച പഞ്ചചേന്ദ്രിയഗോചരാഃ. ഇച്ഛാ ദ്വേഷഃ സുഖം ദുഃഖം സംഘാതശ്ചേതനാ ധൃതിഃ ഏതക്ഷേത്രം സമാസേന സവികാരമുദാഹൃതം. അമാനിത്വം മദംഭിത്വം അഹിംസാ ക്ഷാന്തരാജവം ആചാര്യോ ഭാസനം ശൗചം സ്ഥൈര്യമാത്മവിനിഗ്രഹഃ. ഇന്ദ്രിയാർത്ഥേഷു വൈരാഗ്യം അനഹങ്കാരം ഏവ ച ജന്മ മൃത്യുജരാ വ്യാധി ദുഃഖദോഷാനുദർശനം. അസക്തിരനഭിഷംഗഃ പുത്രദാരഗൃഹാദിഷു നിത്യം ച സമചിത്തത്വം ഇഷ്ടാനിഷ്ടോപപത്തിഷു. മയി ചാനന്യയോഗേന ഭക്തിരവ്യഭിചാരിണി വിവിക്തദേശസേവിത്വം അരതിർജന സംസദി. അധ്യാത്മജ്ഞാനനിത്യത്വം തത്ജ്ഞാനാർത്ഥദർശനം ഏതജ്ഞാനമിതി പ്രോക്തം ജ്ഞാനം യതതോ അന്യഥാ. ജ്ഞേയം യത്തത് പ്രവക്ഷ്യാമി യജ്ഞാത്വാമൃതമസ്നുതേ അനാദിമത്പരം ബ്രഹ്മ ന സത്തന്നാസുദുച്യതേ. സർവദഃ പാണിപാദം തൽസർവദോ അക്ഷിശിരോമുഖം സർവദഃ ശ്രുതിമല്ലോകേ സർവമാവൃത്യ തിഷ്ഠതി. സർവേന്ദ്രിയാഭാസം സർവേന്ദ്രിയ വിവർജിതം അസക്തം സർവഭൃശ്ചൈവ നിർഗുണം ഗുണഭോക്തൃ ച. ബഹിരന്തശ്ച ഭൂതാനാം അജരം ചരമേവ ച സൂക്ഷ്മത്വാत् തദവിജ്ഞേയം ദൂരസ്ഥം ചാന്തികേ തത്. അവിഭക്തം ച ഭൂതേഷു വിഭക്തമിവ ച സ്ഥിതം ഭൂതഭർതൃച്വതജ്ഞേയം ഗ്രസിഷ്ണു പ്രഭവിഷ്ണു ച. ജ്യോതിഷാമഭിതജ്യോതിസ്തമസഃ പരമുച്യതേ ജ്ഞാനം ജ്ഞേയം ജ്ഞാനഗമ്യം ഹൃദി സർവസ്യ വിഷ്ഠിതം. ഇതി ക്ഷേത്രം തദാ ജ്ഞാനം ജ്ഞേയം ചോക്തം സമാസദഃ
मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यन्यादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् कारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि पुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सद् असद्यो निजन्मसु उपदष्टानुमन्दा च कर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहे अस्मिन् पुरुषः परः च एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि न स भूयो अभिजायते ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये संज्ञेन योगेन कर्मयोगेन चापरे अन्येत्येवमजानन्दः श्रुत्वा नेभ्य उपासते ते अभिजातितरं देव मृत्युं श्रुतिपरायणाः यावल्सं जायते किश्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्र क्षेत्रज्ञ संयोगात् तद्विधि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन् स विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हीनश्चात्मनात्मानं ततो याति परां गतिम् प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतप्रजग्भावम् एकस्थम् अनुपश्यति तद एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मा नोपलिप्यते यदा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तदा कृष्णं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृतिमोक्षं च ये विदुर्यान्ति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे त्रयोदशोऽध्यायं समाप्तं। हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे राम Hare. Arya R. Nair, please unmute. Unmute, please. Yes. Okay, you can start. चतुर्दशोऽध्यायः श्रीभगवान् उवाच Voice louder, bit louder. Amrita Mataji, can you please tell her in Malayalam? Yes, Mataji. Can you speak a bit louder, please? Okay. Yeah. श्रीभगवान् उवाच परं भूय प्रवक्ष्यामि ज्ञानानं ज्ञानमुत्तमं
यज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गतः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमगाधः सर्गे दीनोपजायन्ते प्रलयेन व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तया सम्भवन्ति या तासां ब्रह्म महद्योनि जहं बीजप्रदपिता सत्त्वं रजस्तमा इति गुणः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहीनमव्ययम्. Voice bit louder. It's very low. Can you please keep mic near to your this? Yes. तत्र सत्त्वं निर्मलत्वात् प्रकाशगमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघा रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं समस्तज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभि तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजकर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युदा रजस्तमश्चभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वधारेषु देहोऽस्मिन् प्रकाश उपजायते ज्ञानं यथा तथा विद्या तीव्रतं सत्त्वमित्युदा लोभः प्रवृत्त्यारम्भः कर्माणमस्मस्पृहा राजस्येदानि जायन्ते विवर्ते भारतर्षभा अप्रकाशो अप्रवर्ते च प्रमादो मोह एव च तमस्येदानि जायन्ते विवर्ते कुरु नन्दना यथा सत्त्वे प्रवर्तेतु प्रलयं यादि देहभृत् तदोत्तमाविदं लोकान् प्रतिपद्यते तेजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रहीनस्तमसि मूढयोनिषु जायते कर्माण सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं विज्ञानं तमसः फलं सत्त्वा सञ्जयते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवदो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठति राजसः जगन्यागुणं वृत्तिस्था अधे गच्छति तामसः ज्ञानं गुणोऽप्यकर्तारं यथा दृष्टानुपश्यति गुणेभ्य च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानदीतीन्द्रे देहि देहसमुद्भावन् जन्म मृत्युजरा दुःखैर्निमित्तोऽमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेता नदीदो भवति प्रभो किमाचारः कथं चैदं स्त्रीन् गुणानभिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डवा न देष्टि सम्प्रवर्तानि न निवर्त्यानि काङ्क्षते उदासीनवदासीनो गुणर्यो न विचार्यते गुणवर्तन्ते इत्येव ये अवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्णकाञ्चनः तुल्यप्रिया प्रियो धीरा तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्या तुल्यमित्रादिपक्षयो सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां चायो अभिचारेण भक्तियोगेन सेवते सगुणान् समतीतैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्यवस्य च शाश्वतस्य च धर्मस्य सुखसेकान्तकस्य च ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादः गुणत्रयोगनाम चतुर्दश. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम. Yes, Leela Mataji, please unmute.
Leela Mataji, please unmute. Leela's iPhone. Unmute ಮಾಡಿ. Yes ma'am. Shri Bhagavanuvacha ಊರ್ಧ್ವಮೂಲಮದಶಾಕಂ ಜೋರಾಗಿ ಹೇಳಿ. ಅಶ್ವತ್ಥಂ. ನಿಮ್ಮ ವಾಯ್ಸ್ ಕೇಳ್ತಾ ಇಲ್ಲ, ಸ್ವಲ್ಪ ಜೋರಾಗಿ ಹೇಳಿ. ಊರ್ಧ್ವಮೂಲಮದಶಾಕಂ ಅಶ್ವತ್ಥಂ ಪ್ರಾಹುರವ್ಯಯಂ ಛಂದಾಂಸಿ ಯಸ್ಯ ಪರ್ಣಾನಿ ಯಸ್ತಂ ವೇದ ಸ ವೇದವಿದ್ ಅಧಶ್ಚೋದ ಹರೇ ಕೃಷ್ಣ. ವಿಷಯ ಪ್ರಸಾನಿ ಬಯಲೋಕೆ ನ ರೂಪಮಶೇಷ. ಹರೇ ಕೃಷ್ಣ, ನಿಮ್ಮ ಲೈನ್ ಪ್ರಾಬ್ಲಮ್ ಇದೆ. ಹಲೋ, ಕೇಳ್ತಾ ಇಲ್ಲಮ್ಮ, ನಿಮ್ಮ ಲೈನ್ ಡಿಸ್ಟರ್ಬೆನ್ಸ್ ಇದೆ. ಹೌದಾ? ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಒಂದ್ ಶ್ಲೋಕ. ನ ರೂಪಮಶೇಷ ನ ರೂಪಮಸ್ उपलभ्यते नान्तो न अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते. ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ, ಮ್ಯೂಟ್ ಆಗಿದ್ದೀರಿ. ಹರೇ ಕೃಷ್ಣ. ತಥಾ ಪದಂ ತತ್ ಪರಿಮಾರ್ಗಿತವ್ಯಂ ಯಸ್ಮಿನ್ ಗತಾ ನ ನಿವರ್ತಂತಿ ಭೂಯಃ ತಮೇವ ಚಾದ್ಯಂ ಪುರುಷಂ ಪ್ರಪದ್ಯೆ ಯಥಾ ಪ್ರವೃತ್ತಿಃ ಪ್ರಸೃತಾ ಪುರಾಣಿ. ಹರೇ ಕೃಷ್ಣ. ಶೋಭಾ ಮಾತಾಜಿ, ಹರೇ ಕೃಷ್ಣ. ಮೂವ್ ಮಾಡ್ತೀರಾ? ನಿರ್ಮಾಣ ಮೋಹ ಜಿತ ಸಂಗ ದೋಷ ಆಧ್ಯಾತ್ಮ ನಿತ್ಯ ವಿನಿವೃತ್ತ ಕಾಮಃ ದ್ವಂದ್ವೈರ್ವಿಮುಕ್ತಾಃ ಸುಖ ದುಃಖ ಸಂಜ್ಞೈರ್ ಗಚ್ಚಂತ್ಯಮೂಢಾಃ ಪದಮವ್ಯಯಂ ತತ್ ನ ತದ್ಭಾಸಯತಿ ಸೂರ್ಯೋ ನ ಶಶಾಂಕೋ ನ ಪಾವಕಃ ಯದ್ಗತ್ವಾ ನ ನಿವರ್ತನ್ತೆ ತದ್ಧಾಮ ಪರಮಂ ಮಮ. ಮಮೈವಾಂಶೋ ಜೀವಲೋಕೆ ಜೀವಭೂತಃ ಸನಾತನಃ ಮನಃ ಷಷ್ಠಾನಿ ಇಂದ್ರಿಯಾಣಿ ಪ್ರಕೃತಿಸ್ಥಾನಿ ಕರ್ಷತಿ ಶರೀರಂ ಯದವಾಪ್ನೋತಿ ಯಚ್ಚಾಪ್ಯುತ್ಕ್ರಾಮತೀಶ್ವರಃ ಗೃಹೀತ್ವೈತಾನಿ ಸಂಯಾತಿ ವಾಯುರ್ಗಂಧಾನಿ ವಾಶಯಾತ್ ಶ್ರೋತ್ರಂ ಚಕ್ಷುಃ ಸ್ಪರ್ಶನಂ ಚ ರಸನಂ ಘ್ರಾಣಮೇವ ಚ ಅಧಿಷ್ಠಾಯ ಮನಶ್ಚಾಯಂ ವಿಷಯಾನ್ ಉಪಸೇವತೆ ಉತ್ಕ್ರಾಮಂತಂ ಸ್ಥಿತಂ ವಾಪಿ ಭುಂಜಾನಂ ವಾ ಗುಣಾನ್ವಿತಂ ವಿಮೂಢಾನಾನು ಪಶ್ಯಂತಿ ಪಶ್ಯಂತಿ ಜ್ಞಾನಚಕ್ಷುಷಃ ಯತಂತೋ ಯೋಗಿನಶ್ಚೈನಂ ಪಶ್ಯಂತ್ಯಾತ್ಮನ್ಯವಸ್ಥಿತಂ ಯತಂತೋ ಅಪಿ ಅಕೃತಾತ್ಮಾನೋ ನೈನಂ ಪಶ್ಯಂತ್ಯಚೇತಸಃ ಯದಾದಿತ್ಯಗತಂ ತೇಜೋ ಜಗದ್ಭಾಸಯತೆಖಿಲಂ ಯಚ್ಚಂದ್ರಮಸಿ ಯಚ್ಚಾಗ್ನೌ ತತ್ತೇಜೋ ವಿಧಿ ಮಾಮಕಂ ಗಾಮಾವಿಶ್ಯ ಚ ಭೂತಾನಿ ಧಾರಯಾಮ್ಯಹಮೋಜಸಾ ಪುಷ್ಣಾಮಿ ಚೌಷಧಿ ಸರ್ವಃ ಸೋಮೋ ಭೂತ್ವಾ ರಸಾತ್ಮಕಃ ಅಹಂ ವೈಶ್ವಾನರೋ ಭೂತ್ವಾ ಪ್ರಾಣೀನಾಂ ದೇಹಮಾಶ್ರಿತಃ
प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्था स्मृतिर्ज्ञानम् आपोहनंश्च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्व अन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवम् असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदं मुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे राम हरे हरे। Yes, chapter 16. Prema Nagesh. Hare Krishna, Prema Nagesh. Please raise your hand. I think Prema Nagesh has some connection problem. Anyone would like to recite chapter 16? Please message me. Meera Puneet. Hare Krishna. Yes. Hare Krishna Mataji. ಓದ್ತಿರಲ್ಲ ನೀವು? ಓದ್ತೀನಿ ಮಾತಾಜಿ. ಓಕೆ. ಪರ್ಚೇಸ್ ಮಾಡಿದಿರಲ್ಲ? ಮಾಡಿದ್ದೀನಿ ಮಾತಾಜಿ. ಓಕೆ. ಎಸ್. ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತಾ ಅಥ ಷೋಡಶೋಧ್ಯಾಯಃ ದೈವಾಸುರ ಸಂಪದ್ ವಿಭಾಗ ಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಅಭಯಂ ಸತ್ವ ಸಂಶುದ್ಧಿ ಜ್ಞಾನಯೋಗ ವ್ಯವಸ್ಥಿತಿಃ ದಾನಂ ದಮಶ್ಚ ಯಜ್ಞಶ್ಚ ಸ್ವಾಧ್ಯಾಯಸ್ತಪ ಅರ್ಜವಂ ಅಹಿಂಸಾ ಸತ್ಯಮಕ್ರೋಧಃ ತ್ಯಾಗ ಶಾಂತಿರಪೈಶುನಂ ದಯಾ ಭೂತೇಷ್ವಲೋಲುಪ್ತಂ ಮಾರ್ದವಂ ಹ್ರೀರಚಾಪಲಂ ತೇಜ ಕ್ಷಮಾ ಧೃತಿ ಶೌಚಂ ಅದ್ರೋಹೋ ನಾತಿ ಮಾನಿತಾ ಭವಂತಿ ಸಂಪದಂ ದೈವೀಂ ಅಭಿಜಾತಸ್ಯ ಭಾರತ ದಂಭೋ ದರ್ಪೋಭಿಮಾನಶ್ಚ ಕ್ರೋಧ ಪಾರುಷ್ಯಮೇವ ಚ ಅಜ್ಞಾನಂ ಚಾಭಿಜಾತಸ್ಯ ಪಾರ್ಥ ಸಂಪದಮಾಸುರೀಂ ದೈವೀ ಸಂಪದ್ವಿಮೋಕ್ಷಾಯ ನಿಬಂಧಾಯ ಸುರೀಮತಾ ಮಾ ಶುಚ ಸಂಪದಂ ದೈವೀಂ ಅಭಿಜಾತೋಸಿ ಪಾಂಡವ ದ್ವೌ ಭೂತ ಸರ್ಗೌ ಲೋಕೇಸ್ಮಿನ್ ದೈವ ಅಸುರ ಏವ ಚ ದೈವೋ ವಿಸ್ತರಶ ಪ್ರೋಕ್ತ ಆಸುರಂ ಪಾರ್ಥ ಮೇ ಶೃಣು ಪ್ರವೃತ್ತಿಂ ಚ ನಿವೃತ್ತಿಂ ಚ ಜನಾನಾ ವಿದುರಾಸುರಾಃ ನ ಶೌಚಂ ನಾಪಿ ಚಾಚಾರೋ ನ ಸತ್ಯಂ ತೇಷು ವಿದ್ಯತೆ
असत्यम् अप्रतिष्ठन्ते जगादाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तमुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रुः हनिष्ये च परानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानः द्विषत क्रूरान् संसारेषु नराधमान् क्षिपाम्यज्जस श्रम शुभान् आसुरीष्वेष्व योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां त्रिविधं नरकस्येदं द्वारं नाशनमात्मना कामक्रोधस्तथा लोभ तस्मादेतत्र यत्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारैस्त्रिभिर्नः आचरत्यात्मनः श्रेय ततो याति पराङ्गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधिनोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे द्वैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्ण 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 हरे हरे राम हरे राम राम हरे हरे कृष्ण हरे कृष्ण हरे राम हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। Ramakrishnan Devi, please unmute.
हरे कृष्ण। हरे कृष्ण। भगवते वासुदेवाय अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुनोवाच ये शास्त्र विधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां स्वभावजा सात्विकी राजसी चैव तामसी च इति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यश्रद्धः स एव सः। यजन्ते सात्विका देवान् यच्चरन्शांसि राजसाः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ताः कामरागफलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारत्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहाराः सात्विकी प्रियाः। खट्वं ललवणाद्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः। यातायामं गतरसं भूते पर्युषितं च यद् उत्तिष्ठमपि चामेद्यं भोजनं तामसप्रियम्। अपलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेदि मनः समादाय स सात्विकः। अभिसन्धाय तु बलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विधिराजसं। विधिहीनम् असृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यम् अहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यद् स्वाध्यायप्यसनं चैव वाङ्मयं तव उच्यते। मनप्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरेतद् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यद् क्रियते तदिह प्रोक्तं राजसं छलमध्रुवम्। मूढग्राहेणात्मनो यद् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम्। दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकीं स्मृतम्। यद् प्रत्युपकारार्थं बलमुद्दिच्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ओम तत्सदिति निर्देशो ब्रह्मणा त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा। तस्माद् ओमित्युदाहृत्य यज्ञतान तपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनम्। तदिद्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। स
सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सज्जब्द पार्थ युज्यते यज्ञे तपसि दाने च स्थिति सदीति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तब्धं कृतं च यदे असदित्युत्पदे पार्थ न च तद् प्रेत्यनो इह। हरि ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्णा हरे राम हरे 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 राम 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 हरे हरे। Yes, Rajamma, please unmute. ರಾಜಮ್ಮ ಅವರೇ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಹಾ, ಸ್ಟಾರ್ಟ್ ಮಾಡಿ. हरे कृष्णा। अतः अष्टादशोऽध्यायः मोक्ष संन्यास योगः उपसंहार वैराग्यद परिपूर्णते। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च कृषिकेश पृथक् केशिनिसूदनः। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणः। त्याजं दोषवदित्येके कर्म प्राहुर्मनीषणः। यज्ञदान तपः कर्म नात्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म नात्याजं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुनः संगं त्यक्त्वा फलं चैव सा त्यागः सात्विको मतः। न द्वेष्ट्या कुशलं कर्म कुशले नानुषुज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्म फलत्यागी सा त्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पंचमम्। शरीरवाग्मनोभियर्थ कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वात् नासा पश्यति दुर्मति। यस्य नाहङ्कृतो बाहो बुद्धिर्यस्य न लिप्यते
अत्वापि सा इमान् लोकान् नाहन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। हरणं कर्म कर्तेति त्रिविधः कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः। प्रोच्यते गुणसंख्याने यथा वच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्यमीक्षते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ञानं नानाभावन् पृथग्विदान्। वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृष्णावदेकस्मिन् कार्ये सक्तमैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अपलप्रोप्सुना कर्म यत्तत्सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदावृतम्। अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत्सामसमुच्यते। मुक्तसङ्गोहनमादि धृत्य साहस समुन्वितः सिद्धा सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्म फलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतः शब्दः शठो नैकृतिकोलसः विषादि दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जयः। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी। यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयतावत् प्रजानाति बुद्धि सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसावृतः सर्वर्थान् विपरीतांश बुद्धि सा पार्थ तामसी। धृत्या यया धारयते मन प्राणेन्द्रिय क्रियः योगेन व्यभिचारिण्या धृति सा पार्थ सात्विकी। यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलकांक्षी धृति सा पार्थ राजसी। यया स्वप्नं भयाशोकं विषादं मदमेव च न विमुच्यन्ति दुर्मेधः धृति सा पार्थ तामसी। सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति। यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम्। Yes, Vidyavati, please unmute. Hare Krishna, Vidyavati. हरे कृष्ण माताजी। हरे कृष्ण। विषयेन्द्रिया संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतम्। यदग्रे जानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। ब्राह्मण क्षत्रिया विशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावा प्रभवैर्गुणैः। शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च
ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्मा स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजं कृषि गौरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचार्यात्मकं कर्म शुद्धशापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मानिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमर्भ्यत्य सिद्धिं विन्दति मानवः श्रेयन् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावानियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्ता बुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य सा परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मनां नियम्य च शब्दादीन् विषयांस्तत्त्वा रागाद्वेषौ विदस्य च विविक्ता सेवी लघ्वाशी यथा वाक्काय मानसः ध्यानयोगा परो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परम् यावान्याश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादाप्तवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथा चेत्त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य नयोत्सा इति मन्यसे मिथ्यैषा व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते
ಹರೇ ಕೃಷ್ಣ. ಹರೇ ಕೃಷ್ಣ. ನಿಮ್ಮ ಆಡಿಯೋ ಕೇಳ್ತಾ ಇಲ್ಲ. ಹರೇ ಕೃಷ್ಣ. ಎಸ್. मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैशसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च माम्योऽभ्यसूयति या इदं परमं गुह्यं मद्भक्ते स्व अभिधास्यति भक्तिं मयि परं कृत्वा मामे वैशति असंशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्या प्रियतरो भुवि अद्येष्यते च य इमं धर्म्यं संवादमाव्ययोः ज्ञानयज्ञेन तेनाहम् इष्टस्याम् इति मे मतिः श्रद्धवान् अनसूयश्च शृणुयादपि यो नरः सोऽपि मुक्ता शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पाप्रार्थः त्वयि काग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमम् इमम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादश्चाच्युतवान् एतान् गुह्यामहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथायथा स्वयं राजं संसृत्य संवादं मिममद्भुतं केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संसृत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे राम राम हरे कृष्ण। गीता ग्रंथराज की जय, श्रीला प्रभुपाद की जय, श्रीला गुरुदेव की जय, अनंत कोटि वैष्णव वृंद की जय, निताय गौर प्रेमानंदे हरि हरि बोल। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। यस Hare Krishna, requesting all the devotees to stay online for some time. Prabhuji is going to address you to all. Hare Krishna. Hare Krishna. So congratulate all of you for reading Bhagavad Gita. Bhagavad Gita says, Ya idam paramam guhyam mad bhakteshu abhidhashati. So whoever gives this knowledge, paramam guhyam, see, knowledge of Bhagavad Gita that you are speaking is very
sublime. It's not easy to understand, and even by any other way, big scientists, philosophers cannot understand it. Therefore, it is paramam guhyam. Mad bhakteshu vidhashati. If you share this knowledge, which is a great knowledge of Bhagavad Gita, to the devotees, bhakti maim param kritva, you will achieve pure devotion to Krishna. So that is your greatest asset of life. And not only that, mam eveshati asamshayaha. Without any doubt, you go back to Krishna's abode. So this is a beautiful function organized by Mataji, and I think now going on for how many editions, Mataji? We have done more than 1 year now. Almost 1 year. It is going, and now they have started in children also. And after some time, I'll start even youth batch. They can also have at the night time. So that opportunity is there. So it's very nice. You started this initiative, and all the people are chanting. It is also congratulated all of you hearing for 3 hours Gita. It's very nice. So kindly do this every day. Try to understand Bhagavad Gita. Try to read Gita. And let us explain whatever wonderful thing you learn in Bhagavad Gita to other people. So people benefit, people learn. When I was a small child, I asked somebody, what is Gita? Who is Krishna? Krishna, politician. So these kind of things confuse a person. Now you are all exposed to Bhagavad Gita, and also you have been doing the course. You have good understanding. So many people, from one, millions of people will be benefited. And gradually, Chaitanya Mahaprabhu, what he wanted, Prithviche Yotoache Nagaradigram, Sarata Prachare Morana. We can do little bit small. We are doing one drop in that huge ocean of preaching, and I congratulate all of you participating. Now also, when we are going to Mayapur, some of you are joining us, and we are also having a temple to start any day now. So do be part of the temple. Many of you are already part of the temple. Those who want, we are welcome. I have already put this seva on the chat box. Ekadashi is a good day to participate. Hare Krishna Mataji. Thank you. Hare Krishna Prabhuji. Thank you so much for giving me opportunity, this seva. Thank you so much all the devotees for joining with us today. And thank you so much for your support. Our temple project is greatly aided by your generous support. You all can contribute. You can continue to support by giving online at the link which Prabhuji has shared on the chat box. Those who cannot transfer online, you can leave your number on the chat box. I'm going to send you the bank address through WhatsApp, on WhatsApp. Thank you so much. Thanks everyone. Hare Krishna.